श्रीकृष्णः यत्र यत्र भक्तः वर्तते तत्र भक्तम् आकर्षणं कृत्वा अनुग्रहं करोति। कृष्णस्य अर्थ एव आकर्षणम् इति। कर्षति इति कृष्णः। कृष्णः सर्वान् भक्तान् आकर्षति। अतः अस्माकं कृष्णः आन्ध्रप्रदेशस्थ पवनकल्याणस्य आकर्षणं कृत्वा अत्र समाहूय अनुग्रहं कृतवान्। ये ये सनातनधर्मरक्षणार्थं विशेषसेवां कुर्वन्ति श्रीकृष्णः तेषाम् इन्विटेशन् प्रेषयति, आगच्छतु इति। अस्माकं नरेन्द्रमोदी महोदयः सनातनधर्मरक्षणार्थं भगवद्गीतारक्षणार्थं विशेषकार्यं करोति। अतः नरेन्द्रमहोदयस्य इन्विटेशन् श्रीकृष्णेन दत्तम्। एवं पवनकल्याणमहोदयश्च सनातनधर्मरक्षणार्थं हिन्दूधर्मरक्षणार्थं विशेषकार्यं विशेषप्रयत्नं करोति। अतः श्रीकृष्णः तस्यापि इन्विटेशनम् आमन्त्रणं दत्तवान्। तम् आहूय विशेष अनुग्रहं कृतवान् भगवद्गीता उत्सव समारोप समारम्भे।